हरिः विश्वस्मै नमः विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषस्साक्षी क्षेत्रज्ञोक्षर एव च योगो योग विदाम् नेता प्रधान पुरुषेश्वरः नारसिंहव केशव पुरुषोत्तमः सर्वः शर्वशिवस्त्राणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभव प्रभुरीश्वरः स्वयम्भूशम्भुरादित्य पुष्कराश्रो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयोर्हिषिकेश पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्पष्टास्थविष्ठस्थविरो ध्रुवः अग्राह्य शाश्वतो कृष्णो लोहिताक्षप्रतर्दनः प्रभुतस्त्रिककुब्धाम पवित्रं मङ्गलम् परम् ईशानप्राणदप्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्श कृतज्ञकृतिरात्मवान् सुरेशः शरणं शर्मा विश्वरेता प्रजा भवः अहः संवत्सरो व्यालप्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धःसिद्धिः सर्वादिरच्युतः वृषा कपिरमीनात्मा सर्वयोगविनिःसृतः वसुर्वसुमना सत्यः समात्मा संमितः समः अमोघपुण्डरी काक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिराब्रभुर्विश्वयोनिः शुचिश्रवाः अमृतशाश्वतस्थाणुर्वरारोहो महातपः सर्वगस्सर्वविभ्रानुर्विश्वक्सेनो जनार्दनः वेदो वेद विदव्यङ्गो वेदाङ्गो वेदवित् कविः लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्षकृताकृतः क्रुता चतुरात्मा चतुर्व्यूह चतुर्दंष्टश्चतुर्भुजः ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनि पुनर्वसुः उपेन्द्रो वामनप्रांशुर्मोहशुचिरुर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मानि यमो यमः वेद्यो वैद्यः सदायोगी विरहा माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः महा अलिर्देश्य वपुष्यीमान्मेयात्मा महाद्रिधृक महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीशिरदमनोऽहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभस् सुतपा पद्मनाभप्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणशास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धामः सत्यः सत्यपराक्रमः निमिषो निमिषस्रग् वाचस्पतिरुदारधिः अग्रणि ग्रामणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृत्तः प्रमर्दनः अहः संवर्त रलिलो धरणी धरः सुप्रसादप्रसन्नात्मा विश्वधृग्विश्वभुग् विभुः सत्कर्ता सत्कृतः साधुर्जन्धुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्ट शिष्टकृच्छुचिः सिद्धार्थस्सिद्धसङ्कल्पस्सिद्धिदस्सिद्धि साधनः वृषा हि वृषभो रुशा विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्ली महेन्द्रो वसुधो वसुः नैकरूपो बृहद्रूप शिपिविष्टप्रकाशनः ओजस्तेजोद्युतीधरः प्रकाशात्मा प्रतापनः रुद्धस्पष्टाक्षरो मन्त्रश्चन्द्रां शुर्भास्करद्युतिः अमृतां शुद्भवो भानुशशबिन्दुस्सुरेश्वरः औषधं जगतस्येतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पवन पावनो पावन, नलः कामः हा कामकृत्तान्तः कामः कामप्रदः प्रभुः युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टशिष्टेश्च शिखण्डी हुषो वृषः क्रोधहा क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रथितप्राणप्राणदो वासवानुजः अपां निधिरधिष्ठानामप्रमत्तप्रतिष्ठितः स्कन्द स्कन्दधरो धूर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेव भानुरादिदेवः पुरन्धरः अशोकतारणस्तार शूरश्शौरिर्जनेश्वरः अनुकूलश्च तावर्तः पद्मि पद्मनाभोरविन्दाक्ष पद्मगर्भश्चरीरभृत् महर्धिरुद्धो वृद्धात्मा महाशोगरुडध्वजः अतुलशरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवांसमितिञ्जयः विक्षरोरोहितो मार्गो हेतुर्दामोदर सः महीधरो महाभागो वेगवानम् मिताशनः उद्भवक्षोभणो देवः श्रीगर्भ करणं कारणं कर्ता विकर्ता गहनो गुह व्यवसायो व्यवस्थानसंस्थानस्थानदो ध्रुवः परमस्पष्टतुष्टपुष्टशुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुषप्राणप्राणदप्रणवः पृथुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनकाल परिग्रह उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणु प्रमाणं विजमव्ययम् र्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्थविष्टो भुर्धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमक्षामः समीहनः यज्ञ ईजो महेजश्च क्रतुस्सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुहृतस् सुघोषः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापन स्ववशो व्यापी नैकात्मा नैककर्म कृनगर्भो धनेश्वरः धर्मगुब्धर्म कृद्धर्मी सत्सत् शरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्ति नेमि सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतभृद्भोक्ता कपिन्द्रो भूरि दक्षिणः सोमपोमृतपः सोमपुरुजित्पुरुसत्तमः विनयोजय सत्यसन्धो दाशार्ह सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भोनिधिरनन्तात्मा महोदधीशयोऽन्तकः अजो महार्ह स्वाभाव्यो जितामित्रप्रमोदनः आनन्दोनन्दनो नन्दः सप्तधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाश्रृङ्गकृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गली गुह्यो गभीरोगहनो गुप्तश्चक्रगदाधरः मेधा स्वाङ्गोजितकृष्णो दृढस्सङ्कर्षणोचितः वरुणो वारुणो वृक्षपुष्कराक्षो महामनः हा। भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यसहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशुरदारुणो द्रविणप्रदः दिवस्कृप् सर्वदृग्वासो वाचस्पतिरयो निजः त्रिसामासामगस्सामनिर्वाणम्भेषजम्भिषक् संन्यासतुच्छ मश्शान्तो निष्ठा शान्तिपरायणं शुभाङ्गश्शान्तिदस्रष्ठा कुमुदकुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ताक्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीद श्रीमताम्बरः श्रीदश्रीश्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकरश्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्ष स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्माविधेयात्मा सत्कीर्तिछिन्नसंशयः उदीर्ण सर्वतश्चक्षुरनिष शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकश्शोकनाशनः हर्चिष्मानर्चितकुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतीरथः प्रद्युम् नोमितविक्रमः कालनेमिहावीरशौहि शूरज्जलेश्वरः त्रिलोकात्मा त्रिलोकेश केशवक्केशिहा हरिः कामदेवः कामपालकामिकान्तकृतागमः अनिर्देशवपुर्विष्णुर्वीरो नन्तो धनञ्जयः ब्रह्मण्यो ब्रह् ब्रह्म कृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्म विद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजामहोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णपूरयिता पुण्यपुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गतिस्सत्कृतिस्सत्ता सद्भुतिस्सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासु हीलयो नलः दर्पहा दर्पदो दर्पा दृप्तो दुर्धरोधा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्तिशताननः शतमूर्तिश्शताननः एको नैकस्य किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गली वीरहाविषमशून्यो घृता शीरचलश्चलः अमालीमाल दोमान्यो लोक सुमेधा धन्य धन्यः सत्यमेधाधराधरः तेजोवृषोद्युतीधरः सर्वशस्त्रभृतां हरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर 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 चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गस् सुन्तु तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवस् सुन्दरस्सुन्दो रत्ननाभस् सुलोचनः अर्को वाजस नः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महारुदो महागर्तो महाभूतो महानिधिः कुमुदकुन्दरकुन्दः पर्जन्यपावनो लीलः अमृताशोऽमृत वपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतसिद्ध शत्रुजिच्छत्रुतापनः न्यग्रोधोदुम्बरोष्वत्थच्छाणुरान्ध्रनिषूदनः सहस्रार्षि सप्तजिह्नः सप्तैधा सप्तवाहनः अमूर्तीरणघोचिन्त्यो भयकृद्भयनाशनः अणुर्बृहत् विशस्थूलो महान् अधृतस्वधृतस्वास्य प्राग् वंशवर्धनः भारभृत्कथितो योगी योगिशः सर्वकामदः आश्रमश्रमणक्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववांसात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायप्रियार्होर्हप्रियकृत्यीति विहाय स गतिर्ज्योतिः सुरुचिर्हूत भुग्विभुः रविर्विरोचनः सूर्यः रविलोचनः अनन्तो हुत भुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षि लोकधिष्ठान्मद्भुतः सनासनातनत्तमः कपिलकपिरव्ययः स्वस्ति दस्वस्ति कृत्स्वस्ति स्वस्ति, स्वस्ति, स्वस्ति दक्षिणः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः विरहारक्षणः सन्तो जीवनपर्यवस्थितः अनन्तरूपनन्तश्रिर्जितमन्युर्भयापः चतुरश्रोगभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी स्वीरो जननो जन जन्मादिर्भीमो भीमपराक्रमः आधारलीलयोधाता पुष्पः स प्रजागरः ऊर्ध्वगसत्पथाचार प्राणदप्रणवप्रणः प्रमाणं प्राणनीलय प्राणभृप्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवस्वस्थरुस्तारः सविता प्रपितामह यज्ञो यज्ञप्रतिर्यज्वा यज्ञो यज्ञवाहनः यज्ञभृत्यज्ञकृत्यज्ञ यज्ञ यज्ञान्तकृत यज्ञगूह्य मन्न मन्नाद मन्ना, एव च आत्मयोलिः स्वयं जातो वैखानः सामगायनः देवकीनन्दनः स्रष्ठाक्षितिशप्पापनाशनः शङ्ख बृन्नन्द कीचक्रीशा धन्वागदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुधः ॐ नम इति वनमाली गदीशाङ्गी शङ्खीचक्री चलन्दकी श्रीमान नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमालि गदिशाङ्गी शङ्खि चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमालि गदीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वासुदेवो भिरक्षतु ॐ नम इति